ब्रह्मासि तम ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं तत्त्वो जायते सर्वं जगदं ते विद्यते सर्वं जगदं
त्वं ब्रह्मत्वं विष्णुत्वं इन्द्रत्वं अग्निस्त्वं वायुत्वं सूर्यत्वं चन्द्रमात्वं ब्रह्म सुभरत्वे नमः ओमादिगताय नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तप्रचोदयात् एकदन्तं चतुर्भुजं पाशवान् कुलधारीं दन्तस्तै विप्राणम् औषधयम् रक्तं मम्बोदरं शुभकरणं रक्तवासं रक्तगन्धान् रक्ताङ्गो रक्ते पुष्पैः पूरितम् भक्तानुकम्पिनम् देवम् विहत्तानम् अच्युतम् मामे भूतो नृत्यादु रूपेण विषाक्तम् एवम् ध्यायति यो नित्यम् स योगिनोदः नमोदाकृते नमो गणपते नमो भगवते नमस्ते अस्तु नम्बोदरा श्रीवन्ताय विघ्ननाथे भवन्ताय श्रीवदमूर्ते नमः ओम् हरिवर्णाम् हरिम् सुरजाम् चन्द्रमाम् हरिमहिम् लक्ष्मीम् जातवेवो महावः ताम् महाभाग जातवेवो लक्ष्मीम् नवकामि यस्याम् हृदयम् विद्येयम् आवश्यो पुराणम् अश्वपूर्वार्घमाद्यामर्तिना भवनी श्रीराम देवी महोभवे श्रीराम देवीम् दुषिताम् ताम् सुपिता हिरण्यप्राकार माताञ्जलन्ति दत्तान् कल्पयन्ति पद्मेन्द्रान्तपूर्णाम् तानि भोगवे श्रियम् चन्द्राप्रवासा युताम् जलन्तीम् श्रीलोके देवदुष्टम्दाराम् त्वाम् पत्नीम् शरणम् प्रपद्ये लक्ष्मीर्मेलसिदाग्नेयादित्यवर्णोद्विद्वेदाकवर्णसुरीश्वरक्षतोपर्वः दश बलानि तवयम् जान्त भार्यान्त भार्याय भार्याय लक्ष्मीम् उपयितवान् देवदृगकीर्तिशमनिनाथः रातोर्भूतोऽस्मिन् राजेऽस्मिन् कीर्तिम् दत्तुम् ददात्मे शुक्तिपासाम् राजेष्ठा महालक्ष्म्या श्रियामिनम् अवोदिभनुमुञ्च सर्वदा हृदय गृहात् नन्दद्वारान्तादशामितपुताम् करिष्णीम् ईश्वरीम् चरुपुतानाम् तापि उपपवे श्रियम् मनसा कामहाकोति वाचसतमसीमहि पशूनामुदेशेतामिषः कर्तवेन प्रजा भूत्वामहि प्रभवकर्तवान् श्रीमन्वासमे कृते मातरम् वर्तमानिम् अपसृजन्तु चित्तानि विद्युदवसमे गृहे निजदेवी मातरम् श्रियम् वासमे कृते आर्द्रामकरणीम् पुष्टिम् पिङ्गलाम् वर्तमानिम् चन्द्राम् हरिणीम् लक्ष्मीम् जातवेयो महावः आर्द्राम्यम् करणीम् पुष्टिम् सुवर्णाम् देवमालिनीम् सूर्याभरणीम् लक्ष्मीम् जातवेयो महावः रामहाका जातवेयो लक्ष्मीम् ृदेहम् पुराणम् पद्मानेपद्मे पद्मे पद्मे देवी पद्मादे पद्मादे देवायन्ति भूत्वा ओम् देवाय देवोदाय कर्मणाभ्यादे पुरुषागतम् हृदयेभ्यो नमः नमो सुभ्यान्याय पुरुषाय जन्मो विद्याय वैकाय नमो एव देवाय ಏನಲ್ಲ.